ज्येष्ठ्यं चम ज्येष्ठ्यं चम ज्येष्ठ्यं चम ज्येष्ठ्यं चम ज्येष्ठ्यं चम ज्येष्ठ्यं चम आधिपत्यं च मे आधिपत्यं च मे आधिपत्यं च मे आधिपत्यं च मे ज्येष्ठ्यं च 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 आधिपत्यं च मे मन्युश्च मे मन्युश्च मे मन्युश्च मे मन्युश्च मे मन्युश्च मे मन्युश्च मे भामश्च मे वामश्च मे भामश्च मे वामश्च मे भामश्च मे वामश्च मे मन्युश्च मे भामश्च मे मन्युश्च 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 मे ज्येष्ठ्यं च आधिपत्यं च मे मन्युश्च मे भामश्च मे ज्येष्ठ्यं च आधिपत्यं च मे मन्युश्च मे भामश्च मे ज्येष्ठ्यं च आधिपत्यं च मे मन्युश्च मे भामश्च मे ज्येष्ठ्यं च आधिपत्यं च मे मन्युश्च मे भामश्च मे ज्येष्ठ्यं च आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे मश्च मे मश्च मे मश्च मे मश्च मेऽम्भश्च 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 मे जेमा च मे क्षेमा च मे जेमा च मे जेमा च मे मश्च मेऽम्भश्च मे जेमा च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा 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 च मे जेमा च मे महिमा च मे जेमा च मे महिमा च मे मश्च मेऽम्भश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च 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 मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे
मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे ज्येष्ठ्यं च म आधिपत्यं च मे ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मन्युश्च मे वामश्च मे मश्च मेऽम्भश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे जेमा च मे महिमा च मे ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा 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 च मे प्रतिमा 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 च मे वरिमा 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 च मे प्रतिमा च मे वर्ष्मा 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 च मे द्राघुया च मे द्रायु द्राघुया च मे द्रागुया च मे द्राघुया च मे द्रागुया च मे द्राघुया च मे द्रागुया च मे वर्ष्मा च मे द्राघुया च मे वर्ष्मा च मे द्रागुया च मे वर्ष्मा च मे द्राघुया च मे वर्ष्मा च मे द्रागुया च मे वर्ष्मा च मे द्राघुया च मे वर्ष्मा च मे द्रागुया च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रागुया च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्ध
वृद्धं च मे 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 वृद्धिश्च मे वृद्धिश्च मे वृद्धिश्च मे वृद्धिश्च मे वृद्धिश्च मे वृद्धिश्च मे वृद्धं च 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 मे वृद्धं च मे वृद्धिश्च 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 मे सत्यं च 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 मे श्रद्धा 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 च मे सत्यं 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 च मे श्रद्धा च मे वृद्धं च मे वृद्धिश्च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च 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 मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे जगच्च मे जगच्च मे जगच्च मे जगच्च मे जगच्च मे धनं च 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 मे जगच्च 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 मे धनं च मे वसश्च मे वसश्च मे वशश्च मे वशश्च मे वशश्च मे वशश्च मे वशश्च मे वशश्च मे त्विषिश्च मे विशिश्च मे
द्विषिश्च मे द्विषिश्च मे द्विषिश्च मे द्विषिश्च मे वसश्च मे द्विषिश्च मे वशश्च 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 मे द्विषिश्च मे जगच्च मे धनं च मे जगच्च मे धनं च मे वशश्च मे द्विषिश्च मे वशश्च मे द्विषिश्च मे जगच्च मे धनं च मे वशश्च मे द्विषिश्च मे जगच्च मे धनं च मे वशश्च मे द्विषिश्च मे जगच्च मे धनं च मे वशश्च मे द्विषिश्च मे जगच्च मे धनं च मे वशश्च मे द्विषिश्च मे जगच्च मे धनं च मे वशश्च मे द्विषिश्च मे जगच्च मे धनं च मे वशश्च मे द्विषिश्च मे जगच्च मे धनं च मे वशश्च मे द्विषिश्च मे येष्यं यम आधिपत्यं यमे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषिश्च मे येष्यं यम आधिपत्यं यमे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषिश्च मे क्रीडा च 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 मे मोदश्च मे मोदश्च मे मोदश्च मे मोदश्च मे मोदश्च मे मोदश्च मे क्रीडा च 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 मे मोदश्च मे जातं च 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 मे जनिष्यमाणं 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 च मे जातं च मे जनिष्यमाणं च मे जातं च मे जनिष्यमाणं च मे जातं च मे जातं च मे जनिष्यमाणं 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 च मे क्रीडा च मे मोदश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे जातं च मे जनिष्यमाणं च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे क्रीडा च मे मोदश्च मे जातं च
मे जनिष्यमाणं च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे ज्येष्ठ्यं यमाधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्ध्यं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे द्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं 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 च मे सुकृतं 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 च मे सूक्तं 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 च मे सुकृतं च मे वित्तं च मे वृत्तं च मे वित्तं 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 च मे वैद्यं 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 च मे वित्तं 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 च मे वैद्यं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे ज्येष्ठ्यं यमाधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्ध्यं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे द्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे भूतं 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 च मे भविष्यच्च मे भविष्यच्च मे भविष्यच्च मे भविष्यच्च मे भविष्यच्च मे भविष्यच्च मे भूतं च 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 मे भविष्यच्च
च मे सुगम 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 च मे सुपथम च म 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 सुगम च मे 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 सुपथम च म भूतं च मे भविष्यत् च मे भूतं च मे भविष्यत् च मे सुगम च मे सुपथम च म सुगम च मे सुपथम च म भूतं च मे भविष्यत् च मे सुगम च मे सुपथम च म भूतं च मे भविष्यत् च मे सुगम च मे सुपथम च म भूतं च मे भविष्यत् च मे सुगम च मे सुपथम च म भूतं च मे भविष्यत् च मे सुगम च मे सुपथम च म भूतं च मे भविष्यत् च मे सुगम च मे सुपथम च म येष्यं जम आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे द्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे भूतं च मे भविष्यत् च मे सुगम च मे सुपथं च म येष्यं जम आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे द्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे भूतं च मे भविष्यत् च मे सुगम च मे सुपथं च म रिद्धं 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 च म रिद्धिश्च मे रिद्धिश्च मे रिद्धिश्च मे रिद्धिश्च मे रिद्धिश्च मे रिद्धिश्च मे रिद्धं च म रिद्धं च म रिद्धिश्च मे रिद्धिश्च मे रिद्धं च म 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 रिद्धिश्च मे क्लृप्तं च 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 मे क्लृप्तिश्च मे क्लृप्तिश्च मे क्लृप्तिश्च मे क्लृप्तिश्च मे क्लृप्तिश्च मे क्लृप्तिश्च मे क्लृप्तं च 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 मे क्लृप्तिश्च मे
ऋद्धं च मरिद्दिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे ऋद्धं च मरिद्दिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे ऋद्धं च मरिद्दिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे ऋद्धं च मरिद्दिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे ऋद्धं च मरिद्दिश्च मे क्लिप्तं च म क्लिप्तिश्च मे ऋद्धं च मरिद्दिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे ज्येष्ठ्यं यम आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वष्मा च मे द्राघुया च मे वृद्ध्यं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे द्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सुक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च मरिद्धं च मरिद्दिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे मतिश्च मे मतिश्च मे मतिश्च मे मतिश्च मे मतिश्च मे सुमतिश्च मे सुमतिश्च मे सुमतिश्च मे सुमतिश्च मे सुमतिश्च मे सुमतिश्च मे मतिश्च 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 मे सुमतिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे क्लिप्तं च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे ज्येष्ठ्यं यम आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वष्मा च मे द्राघुया च मे वृद्ध्यं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे द्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च मरिद्धं च मरिद्दिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे ज्येष्ठ्यं यम आधिपत्यं च मे मन्युश्च मे वामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रागुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपतं च मे वृद्धं च मरिद्धिश्च मे क्लिप्तं
क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मिम्बश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वैद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च मे ऋद्धं च मऋद्धिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे ॐ शान्तिः शान्तिः शान्तिः